सुरार्चिताङ्घ्रिं श्रीकण्ठसर्वादिपदाभिधेयम् श्रीशङ्कराचार्यहृदव्यवासं श्रीचन्द्रमौलीशमहं नमामि चण्डां सुसीतां सुकृशानुनेत्रम् चण्डीष मुख्यप्रमदेण्यपादं षडास्य नागस्य सुशोभिपाश श्रीचन्द्रमौलीश महौलमामि द्रव्यादिसृष्टिस्थितिनाशहेतुं रव्यादितेजांस्य पिभासयन्तम् पव्यायुधादिस्तुतवै भवन्तं श्रीचन्द्रमौलीशमहं नमामि मौलिस्फुरजह्नुसुतासितांसु व्यालेश संवेष्टितपाणिपादौ शूलादिनायुधशोभमानम् श्रीचन्द्रमौलीशमहं नमामि लीलाविनूर्धकृतान्तदर्पौ शैलात्मजासं श्रितवामभागं शूलाग्रनिर्भिल्नसुरारिसङ्गं श्रीचन्द्रमौलीशमहं नमामि शतैः श्रुतीनां परिगीयमानम् यत्तैर्मुनीन्द्रैः परिसेव्यमानम् न तैः सुरेन्द्रैरभिपूज्यमानं श्रीचन्द्रमौलीशमहं नमामि मत्ते भकृत्या परिशोभिताङ्गौ चित्ते यतीनां सततं वसन्तं वित्तेशमुख्यैः परिवेष्टितं तं श्रीचन्द्रमौलीशमहं नमामि हंसोत्तमैश्चेतसि चिन्त्यमानौ संसारपादो निधिकर्णधारौ तं सामगानप्रियमष्टमूर्तिं श्रीचन्द्रमौलीशमरं नमामि न तता गहं नित्यचिदेकरूपं सतां गतिं सत्यसुखस्वरूपम् हतान्धकं हृज्यपराक्रमन्तौ श्रीचन्द्रमौलीशमहौ नमामि मायातिगम् पीतभयं विनिद्रं मोहान्तकौ मृत्युहरौ महेशौ पालाननौ नीलगलं कृपालुम् श्रीचन्द्रमौलीशमहं नमामि मित्रं यस्याखिलसेवधीशः पुत्रश्च विघ्नौघविभेदक्षः पात्रं कृपायाश्च समस्तलोकः श्रीचन्द्रमौलीशमहं नमामि श्रीशात्मभूमुख्यसुरार्चिताङ्घ्रिं श्रीकण्ठसर्वादिपदाभिधेयं श्रीशङ्कराचार्यकृतव्यवासं श्रीचन्द्रमौलीशमहं नमामि चण्डां सुसीतां सुकृशानुनेत्रं चण्डीस मुख्यप्रमदेण्यपादं षडास्य नागस्य सुशोभिपाशं श्रीचन्द्रमौलीश महौलमामि द्रव्यादिसृष्टिस्थितिनाशहेतुम् रव्यादितेजांस्य पिभासयन्तं पव्यायुधादिस्तुतवैभवन्तं श्रीचन्द्रमौलीशमहं नमामि मौलीस्फुरजह्नुसुतासितांशु व्यालेश संवेष्टितपाणिपादौ शूलादिनानायुधशोभमानं श्रीचन्द्रमौलीशमहं नमामि लीलाविनूर्धकृतान्तदर्पं शैलात्मजासं श्रितवामभागं शूलाग्रनिर्भिल्नसुरारिसङ्गम् श्रीचन्द्रमौलीशमहं नमामि सतैः श्रुतीनां परिगीयमानम् यत्तैर्मुनीन्द्रैः परिसेव्यमानं न तैः सुरेन्द्रैरभिपूज्यमानम् श्रीचन्द्रमौलीशमहं नमामि मत्तेभकृत्या परिशोभिताङ्गौ चित्ते यतीनां सततं वसन्तं वित्तेशमुख्यैः परिवेष्टितं तं श्रीचन्द्रमौलीशमहं नमामि हंसोत्तमैश्चेतसि चिन्त्यमानं संसारपादो निधिकन्नधारौ तं सामगानप्रियमष्टमूर्तिं श्रीचन्द्रमौलीशमहं नमामि न तागहं सतां गतिं सत्यसुखस्वरूपम् अतान्धकं हृद्यपराक्रमन्तौ श्रीचन्द्रमौलीशमहो नमामि मायातिगं वीतभयं विनिद्रं मोहान्तकौ मृत्युहरौ महेशौ पालाननौ ना नीलगलं कृपालुं श्रीचन्द्रमौलीशमहं नमामि मित्रं हि यस्याखिलसेवधीशः पुत्रश्च विघ्नौघविभेदक्षः पात्रं कृपायाश्च समस्तलोकः श्रीचन्द्रमौलीशमहं नमामि श्रीशात्मभूमुख्यसुरार्चिताङ्घ्रिं श्रीकण्ठसर्वादिपदाभिधेयम् श्रीशङ्कराचार्यहृतव्यवासं श्रीचन्द्रमौलीशमहं नमामि चण्डां सुसीतां सुकृशानुनेत्रं चण्डीसमुख्यप्रमदेर्यपादौ षडास्य नागस्य सुशोभिपार्श्व श्रीचन्द्रमौलीशमहं नमामि द्रव्यादिसृष्टिस्थितिनाशहेतुं रव्यादितेजांस्य पिभासयन्तं पव्यायुधादिस्तुतवैभवन्तं श्रीचन्द्रमौलीशमहं नमामि मौलिस्फुरजह्नुसुतासितांशुं व्यालेश संवेष्टितपाणिपादौ शूलादिनानायुधशोभमानं श्रीचन्द्रमौलीशमहं नमामि लीलाविनूर्ध्वकृतान्तदर्पं शैलात्मजासंश्रितवामभागं शूलाग्रनिर्भिल्नसुरारिसङ्गं श्रीचन्द्रमौलीशमहं नमामि शतैः श्रुतीनां परिगीयमानम् यत्तैर्मुनीन्द्रैः परिसेव्यमानम् न तैः सुरेन्द्रैरभिपूज्यमानं श्रीचन्द्रमौलीशमहं नमामि मत्ते भकृत्या परिशोभिताङ्गौ चित्ते यतीनां सततं वसन्तम् वित्तेशमुख्यैः परिवेष्टितं तं श्रीचन्द्रमौलीशमहं नमामि हंसोत्तमैश्चेतसि चिन्त्यमानं संसारपादो निधिकर्णधारौ तं सामगानप्रियमष्टमूर्तिम् श्रीचन्द्रमौलीशमहं नमामि नतागहं नित्यचिदेकरूपं सतां गतिं सत्यसुखस्वरूपं हतान्धकं हृद्यपराक्रमन्तौ श्रीचन्द्रमौलीशमहो नमामि मायातिगं वीतभयं विनिद्रं मोहान्तकौ मृत्युहरौ महेशौ पालाननौ नीलगलं कृपालुं श्रीचन्द्रमौलीशमहं नमामि मित्रं हि यस्याखिलसेवधीशः पुत्रश्च विघ्नौघविभेदक्षः पात्रं कृपायाश्च समस्तलोकः श्रीचन्द्रमौलीशमहं नमामि श्रीशात्मभूमुख्यसुरार्चिताङ्घ्रिम् श्रीकण्ठसर्वादिपदाभिधेयं श्रीशङ्कराचार्यहृदव्यवासं श्रीचन्द्रमौलीशमहं नमामि चण्डां सुसीतां सुकृशानुनेत्रम् चण्डीष मुख्यप्रमदे षडास्य नागस्य सुशोभिपार्श्वं श्रीचन्द्रमौलीश महौनमामि द्रव्यादिसृष्टिस्थितिनाशहेतुं रव्यादितेजांस्य पिभासयन्तम् पव्यायुधादिस्तुतवै भवन्तं श्रीचन्द्रमौलीशमहं नमामि मौलिस्फुरजह्नुसुतासितां सुलेश संवेष्टितपाणिपादौ शूलादिनायुधशोभमानम् श्रीचन्द्रमौलीशमहं नमामि लीलाविनूर्ध्वकृतान्तदत्वं शैलात्मजासं श्रितवामभागं शूलाग्रनिर्भिल्नसुरारिसङ्गं श्रीचन्द्रमौलीशमहं नमामि शतैः श्रुतीनां परिगीयमानम् यत्तैर्मुनीन्द्रैः परिसेव्यमानं न तैः सुरेन्द्रैरभिपूज्यमानं श्रीचन्द्रमौलिसमहं नमामि मत्ते भकृत्या परिशोभिताङ्गौ चित्ते यतीनां सततं वसन्तं वित्तेशमुख्यैः परिवेष्टितं तं श्रीचन्द्रमौलीशमहं नमामि हंसोत्तमैश्चेतसि चिन्त्यमानौ संसारपादो निधिकर्णधारौ तं सामगानप्रियमष्टमूर्तिं श्रीचन्द्रमौलीशमलं नमामि नतागहं नित्यचिदेकरूपं सतां गतिं सत्यसुखस्वरूपम् हतान्धकं हृजपराक्रमन्तौ श्रीचन्द्रमौलीशमहौ नमामि मायातिगं वीतभयं विनिद्रं मोहान्तकौ मृत्युहरौ महेशौ पालाननौ नीलगलं कृपालुम् श्रीचन्द्रमौलीशमहं नमामि मित्रं हि यस्याखिलसेवधीशः पुत्रश्च विघ्नौघविभेदक्षः पात्रं कृपायाश्च समस्तलोकः श्रीचन्द्रमौलीशमहं नमामि श्रीशात्मभूमुख्यसुरार्चिताङ्घ्रिं श्रीकण्ठसर्वादिपदाभिधेयं श्रीशङ्कराचार्यहृदव्यवासं श्रीचन्द्रमौलीशमहं नमामि चण्डां सुसीतां सुकृशानुनेत्रं चण्डीस मुख्यप्रमदेण्यपादं षडास्य नागस्य सुशोभिपाशं श्रीचन्द्रमौलीश महौलमामि द्रव्यादिसृष्टिस्थितिनाशहेतुम् रव्यादितेजांस्य पिभासयन्तं पव्यायुधादिस्तुतवैभवन्तं श्रीचन्द्रमौलीशमहं नमामि मौलिस्फुरजह्नुसुतासितांशुं व्यालेश संवेष्टितपाणिपादौ शूलादिनानायुधशोभमानं श्रीचन्द्रमौलीशमघं नमामि लीलाविनूर्धकृतान्तदत्वं शैलात्मजासं श्रितवामभागं शूलाग्रनिर्भिल्न श्रीचन्द्रमौलिशमहं नमामि शतैः श्रुतीनां परिगीयमानम् यत्तैर्मुनीन्द्रैः परिसेव्यमानं न तैः सुरेन्द्रैरभिपूज्यमानम् श्रीचन्द्रमौलीशमहं नमामि मत्तेभृत्या परिशोभिताङ्गं चित्ते यतीनां सततं वसन्तं वित्तेशमुख्यैः परिवेष्टितं तं श्रीचन्द्रमौलीशमहं नमामि हंसोत्तमयैश्चेतसि चिन्त्यमानं संसारपादो निधिकर्णधारौ तं सामगानप्रियमष्टमूर्तिं श्रीचन्द्रमौलीशमरं नमामि नतागहं गहं नित्यचिदेकरूपं सतां गतिं सत्यसुखस्वरूपम् अतान्धकं हृद्यपराक्रमन्तौ श्रीचन्द्रमौलीशमहो नमामि वीतभयं विनिद्रं मोहान्तकौ मृत्युहरौ महेशौ पालाननौ नीलगलं कृपालुं श्रीचन्द्रमौलीशमहं नमामि मित्रं हि यस्याखिलसेवधीशः पुत्रश्च विघ्नौघविभेददक्षः पात्रं कृपायाश्च समस्तलोकः श्रीचन्द्रमौलीशमहं नमामि इति श्रीचन्द्रमौलीश्वरवर्णमालास्तोत्रं समुपू